त्रिलोकात्मने नमः। ओम ईशाय नमः। ओम सर्वेश्वराय नमः। ओम विभुवे नमः। ओम निर्वाणम्बराय नमः। ओम दिव्याय नमः। ओम अच्युताय नमः। ओम रघुमाधवाय नमः। ओम अधोक्षजाय नमः। ओम सर्वाय नमः। ओम गुणमालिन्ये नमः। ओम वरप्रदाय नमः। ओम विश्वम्बराय नमः। ओम अद्भुताय नमः। ओम नखशास्त्राय नमः। ओम नखशास्त्राय नमः। ओम सूर्यज्योतिष्ये नमः। ओम सहस्रबाहवे नमः। ओम सर्वसिद्धिप्रदायकाय नमः। ओम वज्रदंष्टाय नमः। ओम वज्रनखाय नमः। ओम महानन्दाय नमः। ओम सर्वमन्त्रैकरूपाय नमः। ओम सर्वयन्त्रविदारिण्ये नमः। ओम अव्यक्ताय नमः। ओम सुव्यक्ताय नमः। ओम भक्तवत्सलाय नमः। ओम वैशाखशुक्लभूतोद्धताय नमः। ओम शरणागतवत्सलाय नमः। ओम उदारकीर्तये नमः। ओम पुण्यात्मने नमः। ओम महात्मने नमः। ओम चण्डविक्रमाय नमः। ओम वेदत्रय प्रपूज्याय नमः। ओम भगवते नमः। ओम श्रीविष्णवे नमः। ओम पुरुषोत्तमाय नमः। ओम नखशास्त्राय नमः। ओम नखशास्त्राय नमः। ओम सूर्यज्योतिष्ये नमः। ओम सहस्रबाहवे नमः। ओम सर्वसिद्धिप्रदायकाय नमः।